Now moving on, we have Dr. Ganesh Ishwar Bhattji, who is waiting from half an hour for his session. Namaste Acharya, very warm welcome to you. Can you please switch on your video? Yeah, Namaste Acharya. Namaste. So Acharya will today speak on the topic Appaya Dikshita Disha Anandamayadikarana Sutrartha Chintanam, interpretation of Anandamayadikarana Sutras according to as per Appaya Dikshitendra. Just a brief introduction. Dr. Ganesh Ishwar Bhatt is the head of the department and professor in Advaita Vedanta in Rashtriya Samskrita Sansthan in Rajiv Gandhi campus, Sringeri. He was born in Sirsi, North Kannada district, Karnataka. He had his Krishna Yajurveda Adhyayana at Swarnavalli Mutt. After studying Advaita Vedanta under His Holiness Shri Gangadharendra Saraswati Swamiji, he has qualified in the title examination, the Vidwan MA from Karnataka Sanskrit University, and then again MA in Sanskrit from Karnataka State Open University. He received Vidya Varidhi, that is PhD, from Rashtriya Sanskrit Vidyapita, Tirupati, for the thesis, a critical study of Advaita philosophy in Vishnu Purana on the basis of Sridhariya commentary. He completed his B.Ed in Rajiv Gandhi campus, Sringeri. He has edited 7 books and has written several research articles in Sanskrit and Kannada. He has delivered many lectures and regularly participates in Vakyartha Sadas and Kavi Goshtis. Again, welcome Acharya. Please go ahead and start your session. धन्यवादाः. उद्घाट्य योगकलया हृदयाब्जकोशं धन्यैश्चिरादपि यथा रुचि दृश्यमाणः यः प्रस्फुरत्यविरतं परिपूर्णरूपः श्रेयस्समे दिशतु शाश्वतिकं मुकुन्दः. श्रीगुरुभ्यो नमः. दक्षिणाम्नाय शृंगेरी शारदापीठाधीश्वराणां जगद्गुरूणां श्री भारतीतीर्थ महास्वामिनां तथा तत्करकमलसञ्जातानां जगद्गुरूणां विधुशेखर भारती महास्वामिनां च चरणकमलयोः साष्टांग प्रणामान् आदौ समर्पयामि. सम्प्रति अप्पय्य दीक्षितानां संस्मरणे अयमेकः विशिष्टः कार्यक्रमः अद्य प्रचलति. महान् सन्तोषः. अप्पय्य दीक्षिताः अद्वैत वेदांत सिद्धान्तानां रक्षणे बद्धकटयः. ते प्राचीनानां ग्रन्थेषु ये विषयाः स्फुटाः आसन् तान् विषयान् युक्ति प्रमाणद्वारा स्फुटीकुर्वन्ति. अयमेको विशेषः. द्वितीयः, शांकर भाष्यस्य उपरि अद्वैत सिद्धान्तस्य उपरि वा ये आक्षेपाः अन्यैः कृताः तेषाम् आक्षेपाणां निरसनम् अप्पय्य दीक्षितैः कृतम्. तस्यां दिशि न्यायरक्षामणिः मुख्यः ग्रन्थः, यत्र शांकर भाष्यस्य उपरि कृताः आक्षेपाः निरस्ताः. तत्र आदावेव अप्पय्य दीक्षितैः एकः श्लोकः उक्तः. अमुं शारीरकन्याय कलाप परिनिर्मितम् अदृष्टिदोषहरणं कंठे कुरुत सन्मणिम्. अस्य अयमर्थः, यथा दृष्टिदोष निवारणाय कंठे मणिः बध्यते तद्वत् अयं न्यायरक्षामणिः भाष्ये प्रतिपादिताः सिद्धान्ताः यदि सम्यक् दृष्टिगोचराः न भवन्ति तर्हि इमं न्यायरक्षामणिं कंठे धरन्तु. तेन दृष्टिदोषाः निवारिताः भवन्ति, भाष्योक्तः अर्थः स्फुटो भवति इति तैरुक्तम्. तत्र शांकरभाष्यस्य उपरि श्रुतप्रकाशिका ग्रन्थे अनेके आक्षेपाः कृताः. अप्पय्य दीक्षितैः ते आक्षेपाः निरस्ताः भाष्यम् अनुसृत्य. केचन विशेषाः तत्र तैः प्रदर्श्यन्ते.
मया विशिष्य आनन्दमयाधिकरणम् आश्रित्य अत्र किञ्चित् उच्यते। आनन्दमयाधिकरणं जिज्ञासूनां दृष्टौ एतदर्थम् अपि महत्त्वपूर्णं भवति, यतः भाष्यकाराः पूर्णतया वृत्तिकारमते स्थित्वा अधिकरणं निरूप्य ततः परं तस्य निरसनपूर्वकं स्वपक्षम् आरभन्ते। एवञ्च आदौ सर्वात्मना वृत्तिकाराणां मतमेव दर्शितं भाष्यकारैः। अनन्तरम् इदं तु ह्यः वक्तव्यम् इत्यारभ्य स्वीयः सिद्धान्तभूतः पक्षः उक्तः। तत्र सूत्राणां योजनं कथं कर्तव्यम् इति ईषद्दर्शितं भाष्यकारैः। अप्पयदीक्षितैः तमेव पन्थानम् अनुसृत्य सूत्राणाम् अर्थः वर्णितः। एवं विषयः तत्र प्रसक्तः अस्ति। तैत्तरीयोपनिषदि एवं श्रूयते, तस्माद्वा एतस्माद् विज्ञानमयात् अन्योन्तर आत्मानन्दमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविधताम् अन्वयं पुरुषविदः तस्य प्रियमेव शिरः मोदो दक्षिणः पक्षः प्रमोद उत्तरः पक्षः आनन्द आत्मा ब्रह्मपुच्छं प्रतिष्ठा इत्येतद्वाक्यजातं स्वीकृत्य विचारः कृतः। यद्यपि वृत्तिकाररीत्या अस्य अधिकरणस्य स्वरूपमेव अन्यद् भवति, आनन्दमयशब्देन किं जीवः उच्यते उत ब्रह्म इति तत्र विचारः आसीत्। किन्तु भाष्यकाराणां मते, अप्पयदीक्षितानां च मते अधिकरणस्य स्वरूपमेव भिद्यते। तदनुसारम् इदानीम् आनन्दमयः कः इति विचारः न क्रियते, किन्तु तस्मिन् पर्याये ब्रह्मपुच्छं प्रतिष्ठा इति यदुक्तं तत्र आनन्दमयः प्राधान्येन प्रतिपाद्यते, पुच्छशब्दोक्तं ब्रह्म तदवयवः इति स्वीकर्तव्यं वा अथवा आनन्दमयः वर्णितः इति वा, एवं संशयः। तत्र आनन्दमयस्यैव प्राधान्यम् इति पक्षे प्राप्ते आनन्दमयो अभ्यासात् इति सिद्धान्तभूतम् इदं सूत्रम्। अस्य अर्थः कः? आनन्दमयः इत्यस्य आनन्दमय पर्याये ब्रह्मपुच्छं प्रतिष्ठा इति पुच्छशब्दोक्तं ब्रह्मैव प्राधान्येन प्रतिपाद्यते। लक्षणया अयम् अर्थः ग्राह्यो भवति। यतः श्रुत्यर्थारक्षणीयः, तदर्थं सूत्रपदानि श्रुत्यर्थ आनुगुण्येन योजनीयानि भवन्ति। एवञ्च आनन्दमयः इत्यस्य आनन्दमयपर्याये पुच्छशब्दोक्तं ब्रह्म प्राधान्येन प्रतिपाद्यते। हेतुः तत्र उक्तः अभ्यासात्। आनन्दमयः अभ्यासात्। अभ्यास इत्यस्य पुरतः अभ्यासविषयत्वात्। निगमनश्लोके यः अभ्यासः वर्तते तद्विषयो भवति ब्रह्म। कोऽयं निगमनश्लोकः इति चेत् प्रागुक्तस्यैव अर्थस्य हेतुप्रदर्शनपूर्वकं पुनर्वचनं निगमनम् इत्युच्यते। अत्र श्लोको नाम मन्त्रः। एवं तैत्तरीयोपनिषदि सः निगमनश्लोकः भवति। असन्नेव स भवति असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेद्वेद सन्तमेनं ततो विदुः। अस्य अयमर्थः, यदि कश्चित् ब्रह्म असत् इति वेद, असत् इति मन्यते, तर्हि सः असन्नेव भवति, पुरुषार्थात् प्रच्युतो भवति। यदि ब्रह्म सदिति वेद तर्हि पुरुषार्थं प्राप्नोति इति तस्य मन्त्रस्य अर्थः। अस्मिन् मन्त्रे आनन्दमयः कः इति विचारार्थं ब्रह्मैव प्रधानम् इति निर्णयार्थं स्पष्टतया हेतुरुक्तः। ब्रह्मणः वेदनम् अवेदनं च अत्र उक्तम्। एवञ्च निगमनश्लोके ब्रह्मणः वेदनम् अवेदनं च उक्तम्। अर्थात् वेदनविषयतया ब्रह्म उक्तम् इत्युक्तौ
ब्रह्मणः प्राधान्यं वर्तते। एवञ्च पुच्छशब्दोक्तं ब्रह्म स्वप्राधान्येन प्रतिपाद्यं निगमनश्लोकस्थ ब्रह्मशब्द अभ्यास विषयत्वात् इति। तत्र अभ्यासः इत्युच्यते, अभ्यासो नाम एकं तात्पर्यलिङ्गम् इति प्रसिद्धं वर्तते। अतः अभ्यासविषयः तेन तात्पर्यविषयः ब्रह्म। यदि ब्रह्म स्वप्राधान्येन अत्र न प्रतिपाद्येत तर्हि ब्रह्मशब्द अभ्यासः न स्यात्। अतः ब्रह्म प्राधान्येन प्रतिपाद्यम्। एवं पुनः तत्र शङ्का कृता अस्ति, तर्हि यदेष आकाश आनन्दो न स्यात् इत्यादि श्रुतौ आनन्दशब्दस्यापि अभ्यासः वर्तते। पूर्वपक्षानुसारम् आनन्दः आनन्दमयः इति द्वयम् एकमेव। एवञ्च अभ्यासविषयत्वम् इति यः हेतुः उक्तः सः हेतुः असिद्धः। यदेष आकाश आनन्दो न स्यात् इति अभ्यासविषयत्वम् अनेकत्र तस्याम् उपनिषदि अनेकवारम् आनन्दशब्दः आनन्दमयशब्दः श्रुतः इति कृत्वा अभ्यासविषयत्वम् आनन्दमयस्यात् सम्भवति। तेन तस्यापि प्राधान्यं भवितुम् अर्हति, ब्रह्मैव प्रधानम् इत्यतः इति हेतोः असिद्धिशङ्कायां दीक्षितानाम् इदं कौशलं ते वदन्ति हेतुः न असिद्धः। कुतः? इदं सूत्रमेव आवर्तयन्ति। सूत्रं यदि आवर्त्यते तर्हि तत्रैव हेतुरपि सिद्धो भवति। कथम्? आनन्दमयः अभ्यासात् इत्येव पुनः सूत्रं गायति। तस्य कथम् अर्थः भवति? ईक्षतेर्नाशब्दम् इति पूर्वम् अधिकरणम् आसीत्, तस्मात् सूत्रात् नञ् अनुवर्तते, तेन न इति निषेधार्थः लभ्यते। निगमनश्लोक प्रतिपाद्यत्वम् अथवा अभ्यासविषयत्वं नास्ति इति यस्मात् अस्माभिः साधनीयं, तस्मात् इदं साध्यम् अध्यार्तव्यं भवति अभ्यासविषयत्वम्। तदा पूर्णं वाक्यं कथं भवति? आनन्दमयः न अभ्यासविषयः अथवा न निगमनश्लोक प्रतिपाद्यः। कुतः? अभ्यासात्। निगमनश्लोके ब्रह्मशब्दः श्रूयते, न तु आनन्दमयशब्दः। सः ब्रह्मशब्दोऽपि आनन्दमयपरः भवतु इति वक्तुं न शक्यते। अतः ब्रह्मशब्दः परब्रह्मण्येव वर्तते। तस्मात् आनन्दमयः न निगमनश्लोकप्रतिपाद्यः। अभ्यासविषयत्वं तु ब्रह्मणः वर्तते, न तु आनन्दमयस्य। तस्मात् हेतुः न सिद्धः। एवं सूत्रं दीक्षितैः योजितम्। अग्रे विकारशब्दान् नेति चेन्न प्राचुर्यात् इति वर्तते। अनेन सूत्रेण शङ्का काचित् निवर्त्यते। एवं शङ्का जाता आसीत्, विकारः इति वर्तते, विकारशब्दो नाम कः? विकारवाचकशब्दः विकारशब्दः, विकारस्य शब्दः विकारवाचकशब्दः इत्यर्थः। तेन विकारयोग्यः अवयवः लक्ष्यते। तदानीम् अवयवः कः अस्ति अत्र? पुच्छम्। एवञ्च विकारशब्दो नाम पुच्छशब्दः। पुच्छशब्द उक्तत्वात् पुच्छस्य च अवयवत्वात् अवयव्यपेक्षया अवयवस्य अप्राधान्यात् ब्रह्मणः प्राधान्यं नास्ति। अयम् एको अर्थः। किन्तु दीक्षिताः पुनः वदन्ति अत्र विकारशब्दस्य अन्योप्यर्थः भवति विगतः कारः यस्य इति विग्रहः कर्तव्यः। कारः इत्यस्य कोऽर्थः? क्रियते इति कारः, अर्थात् कार्यम् इत्यर्थः। किञ्च विगतं कार्यं यस्य, कार्यं यस्य कार्यमेव किमपि नास्ति तत् विकारः। कः अर्थः एतावता उच्यते? एवं शङ्का अस्ति, यदि ब्रह्मणः प्राधान्यम् उच्यते तर्हि
ब्रह्मपुच्छं प्रतिष्ठा इत्यस्मिन् वाक्ये प्रतिष्ठा इत्यपि पदं वर्तते। तेन आधाररूप अर्थः तेनैव उक्तः अस्ति। अवयव रूप अर्थं परित्यज्य आधाररूप अर्थं यदि स्वीकुर्मः तर्हि आधाररूपः अर्थस्तु प्रतिष्ठापदेन उक्तः। किञ्च अवयवरूपः अर्थः अपि नास्ति। प्रतिष्ठा इत्यर्थः आधारः इत्यर्थोऽपि न भवति पदान्तरस्य सत्त्वात्। तेन पुच्छशब्दः विकारः भवति, विगतं कार्यं भवति, अनर्थक्यम् आयाति पुच्छशब्दस्य। तस्मात् किं कर्तव्यम्? एकः न्यायः वर्तते, अनर्थक्यप्रतिहतानां विपरीतं बलाबलम्। यद्यपि ब्रह्मप्रधानम् इति पक्षः प्रागुक्तयुक्त्यनुसारं भवितुमर्हति, किन्तु यस्मात् पुच्छशब्दस्य वैयर्थ्यमायाति तस्मात् तथा न स्वीकर्तव्यं, किन्तु ब्रह्मपुच्छम् अप्रधानम्, आनन्दमयस्य प्राधान्यम् इति। अनेन अभिप्रायेण विकारशब्दान् नेति चेत् इति शङ्का कृता। तदा उच्यते न प्राचुर्यात्। अस्य कोऽर्थः भवति? अवयवप्राये वचनं प्राचुर्यम्। अस्य कोऽर्थः? पूर्वं चतुर्षु पर्यायेषु अवयवी उक्तः, अवयवाश्च उक्ताः, अयं पञ्चमपर्यायः। पूर्वेषु पर्यायेषु यस्मात् पुच्छशब्देन कश्चिदर्थः उक्त एव, तर्हि अस्मिन्नपि पर्याये पुच्छशब्देन कश्चन अर्थः निर्देष्टव्यो वर्तते। किञ्च न केवलम् एतावत्, ब्रह्म सर्वस्यापि प्रपञ्चस्य आधारः इत्यपि बोधनीयमस्ति। एतत् फलद्वयसिद्धये ब्रह्मपुच्छं प्रतिष्ठा इत्युक्तम्। तेन किं भवति? यथा पूर्वेषु पर्यायेषु पुच्छशब्देन कश्चन अर्थः उच्यते, अत्रापि तथैव पुच्छशब्दः अस्ति, कश्चन अर्थः अस्ति। अवयवः इत्यर्थस्तु न विवक्षितः, किन्तु शब्दः समानः। अपरोप्यर्थः पुच्छं प्रतिष्ठा इत्युक्तम्। प्रतिष्ठा शब्देनैव आधारः उच्यते चेदपि कथम् आधारः इति जिज्ञासा भवति। तदा पक्षित्वेन निरूपितः वर्तते अयम् आनन्दमयः। यथा पक्षिणां पुच्छम् आधारः, एवं आनन्दमयस्य सानन्दमयस्य अर्थात् जगतः आनन्दमयेन सहितस्य तस्य जगतः ब्रह्म पुच्छवत् आधारः। एवञ्च पुच्छवत् पुच्छम् आधारः इति सदृष्टान्तं ब्रह्मणः जगदाधारत्वम् अत्र वर्ण्यते। तेन किमपि पदं निरर्थकं न भवति इति प्राचुर्यात् इति समाधान वाचकेन पदेन उक्तम्। विकारशब्दान् नेति चेन्न प्राचुर्यात्। ततः परं तद्धेतु व्यपदेशाच्च इति वर्तते अग्रिमं सूत्रम्। कोऽर्थः? तत्रापि पुनः शङ्का जाता आसीत् काचित्, सा शङ्का निवर्त्यते। का शङ्का? पूर्वेषु पर्यायेषु अन्नमय प्राणमय मनोमय विज्ञानमय पर्यायेषु अवयविनः प्राधान्यमासीत्। अयं तु अन्तिमः पर्यायः, अतः अस्य मुख्यत्वं वर्तते। इदं महावाक्यस्थानीयं, तानि अवान्तरवाक्यस्थानीयानि। अतः अवान्तरवाक्यघटित महावाक्यस्य अस्य अयमर्थः एवं वर्णनीयः यथा अवान्तरवाक्यविरुद्धो न स्यात्। अतः अत्रापि अवयविनः प्राधान्यं वक्तव्यम्, अर्थात् आनन्दमयस्य प्राधान्यं वक्तव्यम्, न तु ब्रह्मणः। तदा उच्यते तद्धेतु व्यपदेशाच्च इति। अस्य कः अर्थः? तस्य हेतुत्वं, तस्य इत्युक्तौ तस्य आनन्दमयस्य हेतुत्वं व्यपदिश्यते। अर्थात् आनन्दमयस्य तेन सहितस्य सर्वस्यापि उच्यते ब्रह्मणः। कुत्र? सोकामयत, सोकामयत बहुस्यां प्रजाये इति इत्युक्त्वा इदं सर्वम् असृजत इत्युच्यते। कामनापूर्वक स्रष्टृत्वं ब्रह्मणः
उक्तम्। सानन्दमयस्य जगतः कारणत्वमुक्तं ब्रह्मणः। कारणत्वेन प्रतिपाद्यस्य ब्रह्मणः कारणत्वं ब्रह्मणः एव इति न आनन्दमयस्य अर्थात् जीवस्यापि वक्तुं शक्यते खलु। यतः अदृष्टद्वारा जीवोऽपि कारणं भवति अस्य जगतः इति चेत् तथा अत्र नोक्तं। श्रुतिः किं वदति? कामनापूर्वकं सृष्टृत्वं वदति। कामनापूर्वकं सृष्टृत्वं यथा कुलालः अहं घटं कुर्याम् इति इच्छन् इच्छापूर्वकं घटं सृजति, तद्वत् परमात्मा इदं जगत् सृजति। परमात्मा सृजति, जीवः एवं स्रष्टुं न शक्नोति। अतः तद्धेतु व्यपदेशाच्च। दीक्षितः वदन्ति वि इति उपसर्गः अत्र वर्तते। वि इति उपसर्गः इममेव अर्थं वदति। व्यपदेशः व्यपदेशः विशिष्टः अपदेशः, अपदेशः उपदेशः, विशिष्टः उपदेशः वर्तते। तस्मात् इदं ब्रह्मणः एव कारणत्वं वक्तव्यम् इति तद्धेतु व्यपदेशाच्च। तत्र एवं शङ्का अस्ति। तत् इति पदेन पूर्वोक्तः आनन्दमयः परामृष्टः, किन्तु आनन्दमय सूत्रार्थवर्णनावसरे आनन्दमयो अभ्यासात् इत्यत्र आनन्दमय शब्देन लक्षार्थः स्वीकृतः आसीत्। इदानीं कथं वाच्यार्थः स्वीक्रियते इति शङ्का। तदा उच्यते एवं नियमो नास्ति। तदिति सर्वनाम वर्तते। सर्वनामानि प्रागुक्तम् अर्थं परामर्शन्ति इति तु अस्त्येव, किन्तु पूर्वस्मिन् वाक्ये तस्य अर्थः कथमासीत् स एव अर्थः इदानीमपि, नाम अग्रे अनुवृत्तौ सत्यामपि स एव अर्थः भवति इति न नियमः। शब्दः अनुवर्तते, अर्थः भिद्यते इति दृष्टम्। तत्र दीक्षितैः एकं वैदिकम् उदाहरणम्, एकं लौकिकम् उदाहरणम् इति द्वयमपि प्रदर्शितम्। इदानीं केवलं लौकिक उदाहरणमात्रं स्वीकुर्मः। एकः रमणीयः श्लोकः तैः दर्शितः, यत्र प्रागुक्तनियमस्य व्यभिचारः दर्शितः। अर्थोऽपि सर्वनाम्ना यदा अर्थः परामृश्यते सः अर्थः पूर्वस्मिन् वाक्ये यः अन्वितः अर्थः स एव भवेत् इति नियमो नास्ति इति एतद्वक्तुम् एकः श्लोकः। एवं वर्तते। नालीकासनमीश्वरशिखरिणां तत्कन्धरोत्थायिनः गन्धर्वाः पुनरेतदध्वचरिते चक्रे तदुद्धारकः पत्री तत्प्रभुवैरिणां परिवृढो जीवा च यस्याभवत् जीवान्ते वसतां तस्यान्ते वसताम् इत्यपि पाठान्तरं। तस्यान्ते वसतां रिपुक्षय विधौ देवाय तस्मै नमः। कः अस्य श्लोकस्य अर्थः? त्रिपुरासुरसंहारकाले शिवः कथम् आसीत् इति शिवस्य वर्णनम् अत्र प्रस्तुतम्। कथं कृतं? नालीकासनम् इति प्रथमं वर्तते। मेरुपर्वतः तस्य धनुः आसीत्। शिखरिणाम् ईश्वरः नालीकासनं धनुः। अनन्तरं नालीकासनमीश्वरशिखरिणां तत्कन्धरोत्थायिनः इति अग्रे अस्ति। तत्कन्धरोत्थायिनः, तस्य कन्धरात् कण्ठात् उत्थिताः वेदाः। अत्र तच्छब्देन नालीकासन इति शब्दः परामृश्यते, किन्तु नालीकासनम् इत्यस्य पूर्वं धनुः इत्यर्थः आसीत्। इदानीं तु ब्रह्मा प्रजापति इत्यर्थः, अर्थः भिन्नः। पुनः अग्रे गन्धर्वाः पुनरेतदध्वचरिते इति वर्तते। गन्धर्वाः अश्वाः, तत्कन्धरोत्थायिनः ब्रह्मणः कण्ठाद् उत्पन्नाः वेदाः तस्य अश्वाः आसन्। गन्धर्वाः पुनरेतदध्वचरिते इति पुनः एतत् शब्दः वर्तते। इदानीम् एतत् शब्देन गन्धर्वशब्दोक्तः अर्थः परामृश्यते। गन्धर्वो नाम जातिविशेषः, यः जातिविशेषः आकाशे भ्रमति, किन्तु पूर्वं गन्धर्वशब्दस्य अश्व इति अर्थः आसीत्। इदानीं तु अर्थः अन्यो जातः। अग्रे पुनः चक्रे तदुद्धारकः इति वर्तते। चक्रे इत्युक्तौ
एतदध्वचरिते अर्थात गंधर्वाः यस्मिन् अंतरिक्षे चरन्ति तत्र सूर्यः चन्द्रः एतौ उभौ भवतः तौ उभौ रथस्य चक्रे तदुद्धारकः इति यदा अग्रे उच्यते इदानीं तच्छब्देन चक्रशब्दोक्तः अर्थः परामर्श्यते किन्तु इदानीं सुदर्शनचक्रम् इत्यर्थः तदुद्धारकः इत्युक्तौ यः सुदर्शनचक्रं धरति विष्णुः सः पत्री इत्युक्तौ बाणः तत्प्रभुवैरिणाम् इति अग्रे वर्तते तदानीं तु तत्शब्देन पत्री इति शब्देन यः बाणरूपः अर्थः उक्तः सः न परामृश्यते किन्तु पक्षी किञ्च तत्प्रभुवैरिणां परिव्रडः इत्युक्तौ पक्षिणां यः राजा तस्य यः रिपुः वासुकिः सः तत्प्रभुवैरिणां जीवा ज्या आसीत् जीवा अनन्तरं तस्यान्ते वसताम् इति पुनः तच्छब्दः अस्ति इदानीं तच्छब्देन जीवशब्दोक्तः अर्थः परामृश्यते किन्तु ज्या धनुषः रज्जुः सः अर्थः न गृह्यते किन्तु जीवान्ते वसतां तस्यान्ते वसताम् इत्युक्तौ जीवः बृहस्पतिः इदानीं बृहस्पतिः इति अर्थः आगतः बृहस्पतेः ये अन्तेवासिनः देवाः तस्यान्ते वसतां रिपुक्षयविधौ ये देवानां रिपवः असुराः तेषां क्षयविधौ यस्य ईदृशम् उपकरणम् आसीत् तस्मै देवाय नमः देवाय तस्मै नमः इति अयं श्लोकः एतदर्थं प्रदर्शितः प्रागुक्तः कश्चन पूर्वोक्तः अर्थ एव सर्वनाम्ना परामृष्टव्यः इति नियमो नास्ति तथा च तद्धेतु व्यपदेशाच्च इत्यत्र तच्छब्देन आनन्दमयस्य वाच्यार्थ आनन्दमय शब्दस्य वाच्यार्थः स्वीकर्तुं शक्यः इत्युक्तम् अग्रे मान्त्रवर्णिकमेव च दीयते इति सूत्रमस्ति अत्र महान् विशेषो नास्ति भाष्य उक्तार्थापेक्षया केवलं शङ्का निवर्त्यते आनन्दमय इति शब्दः ब्रह्मशब्दापेक्षया प्राक् श्रुतः अतः तस्य प्राधान्यं भवति तदा सिद्धान्तिना उक्तं तथा नास्ति परमोपक्रमे ब्रह्मशब्द इव वर्तते मन्त्रवर्णे सत्यं ज्ञानमनन्तं ब्रह्म इति मन्त्रवर्णे ब्रह्मशब्दः वर्तते स च शब्दः आनन्दमयापेक्षया प्रागेव श्रुतः अस्ति अतः प्राधान्यं यदि उपक्रमानुसारं वदामः तर्हि ब्रह्मणः इव भवति अतः मान्त्रवर्णिकमेव च गीयते ततः परं नेतरोनुपपत्तेः इति सूत्रमस्ति न इतरः अनुपपत्तेः कोऽर्थः इतरः जीवः आनन्दमयः इह प्राधान्येन न प्रतिपाद्यते अनुपपत्ते अस्याम् उपनिषदि अस्यां मूल्याम् आनन्दमय पर्याये यानि वाक्यानि सन्ति तेभ्यः पूर्वं परञ्च ब्रह्मैव प्रतिपाद्यते इति निश्चितम् सत्यं ज्ञानमनन्तं ब्रह्म इत्यत्रापि ब्रह्मैव प्रतिपाद्यते असन्नेव स भवति इत्यत्रापि ब्रह्मैव प्रतिपाद्यते तर्हि पूर्वोत्तरयोः सन्दर्भयोः ब्रह्मणः प्राधान्ये अवगम्यमाने मध्ये अस्मिन्नेव वाक्ये अकस्मात् आनन्दमयस्य प्राधान्यं भवितुं नार्हति इति अनेन सूत्रेण उक्तं नेतरोनुपपत्ते भेदव्यपदेशाच्च इति वर्तते अग्रे तत्र दीक्षिताः वि इति उपसर्गं स्वीकृत्य व्यपदेश शब्दार्थं वदन्ति वि उपदेशः विरोधी अपदेशः उपदेशः व्यपदेशः भेदव्यपदेशः भेद विरोधी उपदेशः भेद विरोधी उपदेशः अत्र वर्तते कथं यतो वाचो निवर्तते इति अन्ते श्रूयते तत्र ब्रह्मणः निर्विशेषत्वात् निर्विशेषे ब्रह्मणि शब्दानां प्रवृत्तिः भवितुं नार्हति इत्युक्तम् कथं यदि विशेषाः भवन्ति तर्हि शब्दाः तत्र प्रवर्तन्ते यथा घटपटादि शब्दाः सविशेषे अर्थे लोके प्रयुज्यन्ते ब्रह्मणस्तु निर्विशेषत्वात् तत्र शब्दाः न प्रवर्तन्ते एवञ्च शब्दाः
अखंड ब्रह्म प्रतिपादनार्थं प्रवृत्ताः तत्र असमर्थाः जाताः निर्विशेषं ब्रह्म प्रतिपादयितुं न शक्नुवन्ति। अतः अनया श्रुत्या कः अर्थः ज्ञाप्यते? ब्रह्मणः निर्विशेषत्वात् निर्विशेषं ब्रह्म एतन्मन्त्र प्रतिपाद्यम् इदमेव ब्रह्म मुमुक्षुभिः विज्ञेयं वर्तते। तर्हि मुमुक्षुभिर्विज्ञेयं यद् ब्रह्म निर्विशेषम् अत एव प्रधानम् इदम् आनन्दमयापेक्षया अप्रधानं भवितुं नार्हति इति अस्य सूत्रस्य एतावान् अर्थः भेदविपदेशः। अनन्तरं कामाच्च नानुमानापेक्षा इति वर्तते। तत्र एवं शङ्का कृता आसीत्, कामशब्दः न इच्छापरः किन्तु काम्यते इति कामः इति विग्रहेण आनन्दरूपः, काम्यः भवति आनन्दः, आनन्दरूपः अर्थः आयाति। तैत्तरीयोपनिषदि भृगुवल्याम् आनन्दो ब्रह्मेति व्यजानात् इति श्रूयते। सः पञ्चमपर्यायः। तर्हि तैत्तरीयोपनिषद्देव भृगुवल्यां पञ्चमपर्याये आनन्दमय आनन्दशब्देन ब्रह्म उच्यते चेत् तस्य स्वप्राधान्यमपि वर्तते चेत् तर्हि अत्रापि तथैव भवतु। पञ्चमपर्याये यदुच्यते तस्य प्राधान्यम्। अतः आनन्दमयः स्वप्राधान्येन प्रतिपाद्यते तैत्तरीयोपनिषदि पञ्चमपर्यायोक्तत्वात् इति काचित् शङ्का आसीत्। तस्य निवारणाय कामाच्च नानुमानापेक्षा इति। इदानीं कामशब्दस्य कः अर्थः? आनन्दः। रसो वै सः रसगुह्येवायं लब्ध्वानन्दी भवति इति वर्तते। तेन किं ज्ञायते? रसः आनन्दः, तं रसं लब्ध्वा अयम् आनन्दमयः आनन्दवान् भवति इत्यर्थः आयाति। तेन भृगुवल्यां पञ्चमपर्याये तत्पर्यायोक्तस्य प्राधान्ये सत्यपि आनन्दस्य प्राधान्ये सत्यपि ब्रह्मवल्याम् एवं भवितुं नार्हति। यतः ब्रह्मवल्याम् आनन्दमयः इत्येतदनन्तरं विज्ञानमयात् अन्यः आत्मा आनन्दमयः इत्युक्त्वा ततः परं पुनः ब्रह्मपुच्छं प्रतिष्ठा इति ब्रह्मशब्दः श्रावितः। तेन अत्र ब्रह्मणः प्राधान्यं, तत्र तु तथा नास्ति भृगुवल्यां। तत्र तु आनन्दो ब्रह्मेति व्यजानात् इत्येतदनन्तरं पुनः ब्रह्मशब्दो वा आनन्दशब्दो वा आनन्दमयशब्दो वा न श्रुतः। अतः अनुमानेनापि आनन्दमयस्य प्राधान्यं न भवति इति कामाच्च नानुमानापेक्षा इति। अन्तिमं सूत्रं भवति अस्मिन् अस्य च तद्योगं शास्ति। अस्य कोऽर्थः? रसो वै सः रसगुह्येवायं लब्ध्वानन्दी भवति इत्यस्मिन् मन्त्रे आनन्दमयस्य ब्रह्माधीनत्वम् उक्तम्। रसस्वरूपः आनन्दस्वरूपं ब्रह्म, तद् ब्रह्म लब्ध्वा अयं जीवः आनन्दमयः आनन्दी भवति। तर्हि ब्रह्मान् अधीनत्वं वर्तते आनन्दमयस्य। तेन आनन्दमयस्य अप्राधान्यं ज्ञायते। अतः अनेन मन्त्रेण यस्मात् आनन्दमयस्य अप्राधान्यम् अवगम्यते तस्मात् अस्मिन्नपि पर्याये, अर्थात् ब्रह्मपुच्छं प्रतिष्ठा इति वाक्यं यत्र वर्तते तस्मिन्नपि पर्याये ब्रह्मणः प्राधान्यं भवति। यतः रसो वै सः इत्यस्मिन् मन्त्रे ब्रह्मणः प्राधान्यम् अवगतं, तस्मात् अस्मिन्नपि मन्त्रे ब्रह्मणः प्राधान्यम् अवगन्तुं शक्यम् इति अस्मिन् अस्य च तद्योगं शास्ति। तद्योगं नाम आनन्दयोगम् अस्मिन् ब्रह्मणि अस्य जीवस्य ब्रह्मणि सत्येव जीवस्य यस्मात् आनन्दप्राप्तिः श्रूयते, आनन्दयोगः श्रूयते, तस्मात् आनन्दमयः जीवः ब्रह्माधीनः इति इदम् अन्तिमं सूत्रम्। एवं दीक्षितैः सिद्धान्तं यः श्रौतः सिद्धान्तः वर्तते तं सिद्धान्तमाश्रित्य सूत्राणां योजनं सम्यक् प्रदर्शितं वर्तते। इदमेकं कौशलम्।
यद्यपि न्यायरक्षामणि ग्रन्थे इतोपि विस्तरेण एकैकं पदम् अर्थात् च शब्दः कुतः इत्येवं रीत्या विस्तरेण वर्णनं कृतं। मया अत्यन्तं संक्षेपेण अत्र उक्तं वर्तते। एवं रीत्या भाष्यस्य निर्दुष्टत्वस्थापने अप्पय्यदीक्षितानाम् एकं विशिष्टं कौशलं वर्तते। आर्षं ज्ञानम् आर्षं सामर्थ्यं तेषां वर्तते। अतः तान् पुनरेकवारम् अहं संस्मरन् अस्याः अद्वैत इंडिका मोक्ष अद्वैत अकाडेमी इति संस्थाद्वारा योऽयं कार्यक्रमः आयोजितः। अस्य कार्यक्रमस्य संयोजकान् सर्वान् नितिन श्रीधर नागराज पातुरी सर्वान् अपि अहं हृदयेन पुनरेकवारं अभिनन्दामि अभिवन्दे च। शुभं भवतु इत्याशास्य विरमामि। धन्यवाद आचार्य for a wonderful presentation on a very important topic. It was a very enlightening presentation, and I now let Dr. Poturi ji to give the English summary for our English audience. Yeah, that was really, as Nitin ji was saying, a wonderful presentation. As always, Ganesh Ishwar Bhatt ji comes with very interesting topics. This was about one of the very important works called Nyaya Rakshamani by Appaya Dikshitendra. And he started with the Mangala Shloka of Nyaya Rakshamani, beautiful, very tasty and very interesting shloka, in which the Appaya Dikshitendra says that the Raksha here is compared to evil eye removal. We have beliefs in traditional homes that there is something called evil eye, and for evil eye removal, money, a dollar in the necklace is kept. So this book is something like evil eye removal for Shankara Bhashya of Brahma Sutra. So what is being done is Nyaya, the reasoning methods in the Shankara Bhashya, are being protected through the evil eye removal money called Nyaya Rakshamani. Is a beautiful shloka by Appaya Dikshitendra. And taking the example of one of the Adhikaranas of Brahma Sutras, the Anandamayadhikarana, the method of the capacity of Appaya Dikshitendra's Nyaya Rakshamani was exemplified, illustrated by Ganesh Ishwar Bhatt ji. This Anandamayadhikarana has sutras from 1112 to 1119, and the first sutra within Anandamayadhikaranam is Anandamayobhyasat. From there the whole discussion starts, and running through all these different sutras, the way Bhashya deals with these sutras. For example, after that there is this Vikara Shabdamneti Chetana Prachuryat, and you have Tadhetu Vyapadeshacha, and you have Mantra Varnikamevacha Giyate, and all these sutras, one after the other, Ganesh Ishwar Bhatt ji went on taking up the Bhashya and the objections raised to the Bhashya statement, and the way Appaya Dikshitendra, using his very clever explanations, very intelligent explanations, how he counters the objections raised to the Bhashya statements for these sutras from 1112 to 1119, which form part of what is called as Anandamayadhikarana. This very title Anandamayadhikarana shows that this is a discussion about the Taittiriya Upanishad Bhriguvalli, and you have Anando Brahmeti Vyajanat there, but along with that there are other statements. For example, Brahma Kshatratishtha is part of that. So the explanation in the Bhashya
runs around these words. For example, whether what is being discussed here is Brahman or Jiva, or what is being discussed here is Ananda or Brahman. What is the actual topic here? So to establish that, what Shankara Bhagavad-pada mentions, that it is actually Brahman that is topic here, the Tatparya, the significance, the emphasis is on Brahman. To establish that, Appaya Dikshitendra brings very interesting logical explanations, convincing explanations. In this case, for example, in the Sutra 112, Anandamayobhyasat, the word Abhyasat is taken and it is explained in many different ways. For example, to emphasize, to bring the emphasis, Appaya Dikshitendra goes to the previous Adhikarana and says, because the previous Adhikarana is beginning with a sutra which has got negation in it. The very first sutra is Ikshate na shabdat. So there, na in the sutra has got a negation. So that negation itself is a basis for why there has to be abhyasa here. And using that logic, Appaya Dikshitendra explains why the word abhyasa is being taken here. And the emphasis on Brahman as the content of the mantra by Bhagavad-pada is being justified by Appaya Dikshitendra using this logic. And what is abhyasa here? Abhyasa is the repetition inside the mantra, inside the Taittiriya Upanishad mantra. And that is also emphasizing the Brahman only. Using his interesting logic, Appaya Dikshitendra establishes that. Though there is a lot of explanation that is to be covered, if I have to translate everything, I would just go to the 1114, Tadhetu Vyapadeshacha. There is this, the whole discussion by Appaya Dikshitendra that is mentioned by Ganesh Ishwar Bhattji is around this Tat, the pronoun Tat, that. So, Ganesh Ishwar Bhattji says that Appaya Dikshitendra comes up with two Laukika and Vaidika explanations for the way we have to take the pronoun Tat, and to explain that the Tat here need not necessarily mean Brahman only that is mentioned in the first sutra. He Appaya Dikshitendra takes up an example of a stotra shloka, stuti shloka. In that, the word tat, and there is another word etat also inside the shloka, they refer to different things in different lines. Showing that example that tat need not always refer to what is mentioned in the previous section only, Appaya Dikshitendra argues that tat need not always mean exactly the same thing. We need not go blindly while taking the meaning of the word tat. And then onwards, the Ganesh Ishwar Bhattji went very quickly. He ran through the remaining sutras. He was also like me now, the way I am saying. He was also saying that it is very difficult to go into the detail, every small detail, the way Appaya Dikshitendra goes. He also says that actually Appaya Dikshitendra goes to the level of even cha, even the avyaya cha. He focuses on that letter cha and discusses the whole logic behind that in such a great detail. So because I cannot take up all such discussions, I am doing it briefly, he said. And to that brief discussion, I am only able to give a very brief summary here. Thank you. Thank you, Nagaraj, and thank you, Shri Ganesh Ishwar Bhattji, for a wonderful talk.